अथ सप्तमः सर्गः। इत्युक्ता राक्षसेन्द्रेण राक्षसास्ते महाबलाः ऊचुः प्राञ्जलयः सर्वे रावणम् राक्षसेश्वरम्। द्विषत्पक्षमविज्ञाय नीतिबाह्यास्त्वबुद्धयः राजन् परिघशक्त्युष्टिशूलपट्टिशकुन्तलम्। सुमहन्नो बलम् कस्माद्विषादम् भजते भवान्। त्वया भोगवतीम् गत्वा निर्जिताः पन्नगायुधि। कैलासशिखरावासी यक्षैर्बहुभिरावृतः। सुमहत्कदनम् कृत्वा वश्यस्ते धनदः कृतः। समहेश्वरसख्येन श्लाघमानस्त्वया विभो। निर्जितः समरे रोषाल्लोकपालो महाबलः। विनिपात्य च यक्षौघान् विक्षोभ्य विनिगृह्य च। त्वया कैलासशिखराद्विमानमिदमाहृतम्। मयेन दानवेन्द्रेण त्वद्भयात् सख्यमिच्छता। दुहिता तव भार्यार्थे दत्ता राक्षसपुङ्गव। दानवेन्द्रो महाबाहो वीर्योत्सिक्तो दुरासदः। विगृह्य वशमानीतः कुम्भीनस्याः सुखावहः। निर्जितास्ते महाबाहो नागा गत्वा रसातलम्। वासुकिस्तक्षकः शङ्खो जटी च वशमाहृताः। अक्षया बलवन्तश्च शूरा लब्धवराः पुनः। त्वया संवत्सरम् युद्ध्वा समरे दानवा विभो। स्वबलम् समुपाश्रित्य नीता वशमरिन्दमा। मायाश्चाधिगतास्तत्र बह्व्यो वैराक्षसाधिपा। शूराश्च बलवन्तश्च वरुणस्य सुतारणे। निर्जितास्ते महाभागचतुर्विधबलानुगाः। मृत्युदण्डमहाग्राहम् शाल्मलीद्रुममण्डितम्। कालपाशमहावीचिम् यमकिङ्करपन्नगम्। महाज्वरेण दुर्धर्षम् यमलोकमहार्णवम्। अवगाह्य त्वया राजन् यमस्य बलसागरम्। जयश्च विपुलः प्राप्तो मृत्युश्च प्रतिषेधितः। सुयुद्धेन च ते सर्वे लोकास्तत्र सुतोषिताः। क्षत्रियैर्बहुभिर्वीरैः शक्रतुल्यपराक्रमैः। आसीद्वसुमती पूर्णा महद्भिरिव पादपैः। तेषाम् वीर्यगुणोत्साहैर्न समो राघवो रणे। प्रसह्यते त्वया राजन् हताः समरदुर्जयाः। तिष्ठ वा किम् महाराजः श्रमेण तव वानरान्। अयमेको महाबाहुरिन्द्रजित् क्षपयिष्यति। अनेन च महाराज माहेश्वरमनुत्तमम्। इष्ट्वा यज्ञम् वरो लब्धो लोके परमदुर्लभः। शक्तितोमरमीनम् च विनिकीर्णान्त्रशैवलम्। गजगच्छपसम्बाधमश्वमण्डूकसङ्कुलम्। रुद्रादित्यमहाग्राहम् मरुद्वसुमहोरगम्। रथाश्वगजतो यौघम् पदातिपुलिनम् महत्। अनेन हि समासाद्य देवानाम् बलसागरम्। गृहीतो दैवतपतिर्लङ्काम् चापि प्रवेशितः। पितामहनियोगाच्च मुक्तः शम्बरवृत्रः। गतस्त्रिविष्टपम् राजन् सर्वदेव नमस्कृतः। तमेव त्वम् महाराज विसृजेन्द्रजितम् सुतम्। यावद्वानरसेनान्ताम् स रामान्नयति क्षयम्। राजन्नापदयुक्तेयमागता प्राकृताज्जनात्। हृदि नैव त्वया कार्या त्वम् वधिष्यसि राघवम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे सप्तमः सर्गः।